परिपालयन्तां न्यायेन मार्गेण महिमैषाः ओ ब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु ॐ स्वस्ति मन्त्रार्थाः सत्याः सबलाः सन्कृति भवन्तो महान्ताः प्रार्थयन्तो दिनत्रयादारभ्य एतत् क्षणपर्यन्तम् एभिर्ब्राह्मणैः भक्तजनैश्च सह अन्योन्यसाहाय्येन अनुष्ठितेषु कर्मसु मन्त्रविपर्यास तन्त्रविपर्यास भक्तिविपर्यास श्रद्धाविपर्यास कालविपर्यासे तच्चति सर्वं साङ्गं यथा शास्त्रानुष्ठितं भूयादिति भवन्तः सर्वे प्रार्थयन्तो आराधितात् परिवारा श्री महागणपतिः सकल विघ्न निवारकः सकल विघ्न आवारकः सपरिवार श्री सिद्धि विनायकः सिद्धि बुद्धि सहित महागणपतिः दशभुज गणपतिः द्विरथ गणपतिः दण्डचूड अग्र गणपतिः वरदो भूत्वा सर्वैः स्वीकृत स्वीकृष्यमाण स्वीकारयिष्यमाण सकल कर्मणि अविघ्न प्रदायकः भूत्वा यजमानैः कृत समस्त कार्येषु सर्वत्र विजय प्रदायकः भूयादिति भवन्तः सर्वे प्रार्थयन्तो सपरिवारौ श्री पुरुषौ प्रसन्नौ सुप्रसन्नौ वरदौ भूत्वा सर्वैः समस्तविध वाङ्मनःकाय जनित दोष निवृत्ति प्रदायकौ भूयास्ताम् इति च तथा श्रीदेवते सुप्रीता सुप्रसन्ना वरदा भूत्वा सर्वेषां गृहे अस्मिन् आश्रमे स्थिरलक्ष्मी स्थैर्यलक्ष्मी धनलक्ष्मी धार्मिकलक्ष्मी कारुण्य सौभाग्यलक्ष्मी अविद्यालक्ष्मी अष्टलक्ष्मी प्रदायका भूयात् सपरिवार श्रीमन्नारायणात्मक पुरुषो नारायणः सुप्रीत सुप्रसन्नो वरदो भूत्वा यजमानानां सर्वेषाम् आस्तिक भक्त महाजनानाम् अस्मिन् भारतदेशे विद्यमानानां सर्वेषां वाङ्मनःकाय जनित दोष निवृत्ति प्रदायकः तथा च धर्माद्यखिल मोक्ष प्रदायकश्च भूयादिति भवन्तः महान्तः अनुगृह्णन्तो सर्वैः धार्यमाण पंचभौतिक शरीरे विद्यमानानां सर्वेषां जनानाम् आराध्य देवता श्री पंचदुर्गा दीपन पुष्पांजल्याख्ये आराध्ययिष्यमाणे देवते सपरिवारे श्री पंचदुर्गे सुप्रीते सुप्रीता सुप्रसन्ना वरदायकाश्च भूयादिति भवन्तः सर्वे अनुगृह्णन्तो तथाश्च श्री महाकाली महालक्ष्मी महासरस्वत्याः सपरिवाराः सुप्रीताः सुप्रसन्नाः वरदायकाश्च भूयासुः इति भवन्तः महान्तः अनुगृह्णन्तो त्रिशक्त्यात्मिका त्रिगुणात्मिका त्रिचण्डिका दुर्गा सुप्रीता सुप्रसन्ना वरदा भूत्वा अस्मिन् गंगातीरे कृत चण्डिका अनुष्ठानेन सुप्रीताश्च भूत्वा अस्माकं सर्वेषां भक्तमहाजनानां सद्गुरूणाञ्च वरप्रदायका भूयादिति भवन्तः अनुगृह्णन्तो अस्मिन् भारतदेशे परिदृश्यमान परस्पर काम क्रोध लोभ मोह निवृत्तिः तथा च परस्पर द्वेषा च परस्पर मदीय संघर्षादिकाः निवृत्ताः भूयासुः इति सर्वे प्रार्थयन्तो सर्वेषां कायिक वाचिक मानसिक ज्ञान
ज्ञान अज्ञान कृत समस्त पाप निवृत्तिर्भूत्वा चित्त शुद्धि द्वारा सकल श्रेयोभिवृद्धि भूयादिति भवन्तः अनुगृह्णन्तो सर्वेषाम् इह जन्मनि अन्य जन्मनि जन्म जन्मनि जन्मान्तरे बाल्य कौमार यौवन वार्धकाद्यवस्थातु जाग्रत् स्वप्न सुषुप्त्यवस्थातु च मनोवाक्काय कर्मभिः असकृदनुष्ठित समस्त पाप निवृत्तिर भूयादिति भवन्तः अनुगृह्णन्तो लोकाः समस्ताः सुखिनो भवन्तीति महान्तः प्रार्थयन्तो सर्वे जनाः सुखिनो भवन्तीति भवन्तः प्रार्थयन्तो समस्त सन्मङ्गलानि भवन्तीति भवन्तः अनुगृह्णन्तो हर नम पार्वती पतये रमण गोविंद युवा सुवादा परिवेशनागात् सहस्रजान् भवति जायमानः अन्धेरासः कवचमुन्नयन्ते स्वाध्यो मनसा देवयन्तः स्वाहा वासो ददाति सर्वदेवत्यं वै वासः सर्वा एव देवताः प्रीणाति वस्त्रं समर्पयामि ॐ या फलिनीर्या अफला अपुष्पायाश्च पुष्पिणीः बृहस्पतिप्रदोदास्तानो मुञ्चन्त्वगुंहसः स्वाहा ॐ या जाता ओषधयो देवेभ्यस्त्रियुगं पुरा मन्दामि बभ्रूणामहगुं शतं धामानि सप्तचः स्वाहा ॐ शतं वो अम्बधामानि सहस्रभुतभोरुहः अथा शतक्रत्वा योजमिमं मे अगलङ्कृतः स्वाहा ॐ पुष्पावते प्रसोवते फलिनीरफला उता अश्वायिव सचित्तरेर्वेरुधः पारजिष्णवः स्वाहा ॐ ओषधीर्षिमातरस्तत्त्वो देवेर्वक्रुमे सहागुं निविघ्नदेर्करपश्चातयमाना स्वाहा ॐ अश्वत्थेवालिशतनं वर्णेवा वसतिष्कृता गोभाजयित्किला सतयत्सनवधमूरुषङ्कः स्वाहा ॐ यदहं वाजयन्ति वा ओषधेर्हस्तादधे आत्मायक्ष्मस्य नश्यति भूत्यादिव गृहो यथा स्वाहा ॐ ताभक्तिवर्णान् तपसाज्जलन्तीं वैरोचनीं कर्मफलेषु जुष्टाः दुर्गां देवीं शरणमहं प्रपद्ये सुतरसितरसे नमः स्वाहा ॐ पुष्पावते प्रसोवते फलिनीरफला उता अश्वा इव सचित्तरेर्वेरुधः पारजिष्णवः स्वाहा ॐ अहिरिव भोगैः प्रियेति वाहं जायाहेतिं परिबाधमानः हस्तघ्नाविष्टा भजुनानि विश्वान् पुमान् सुमागुं सम्परिवादो विश्वतः स्वाहा ॐ ओषधयः सम्पदन्ते सोमेन सह राज्ञा यस्मै करोति ब्राह्मणस्तकं राजन् वारयामसि स्वाहा ओषधेभ्य इदं नमः यज्ञेश्वराय नमः पूर्णफलं समर्पयामि ॐ
ऊर्ध्वानं दिवो अरतिं पृथिव्या वैश्वानरभृताय जातमग्निम् कविकुं सम्राजमतिथिं जनानाभासन्नापात्रं जनयन्त देवाः स्वाहा मूर्धाग्रजलिदं नमः ॐ सप्तदे अग्ने समिधः सप्त ऋक्वाः सप्त ऋषयः सप्तधामप्रियाणि सप्तहोत्राः सप्तधात्वा यजन्ति सप्तयोनिना प्रणस्ता घृतेन स्वाहा ॐ पुनस्त्वादित्या रुद्रावसवः समिन्धतां पुनर्ब्रह्माणो वसुनीधयज्ञैः घृतेनत्वं धनुवा वर्धयस्व सत्याः सन्तो यजमानस्य गावः सुपूर्णा पुनरापता वस्ते भविष्येणावः विषमोच्चकं शतक्रतो स्वाहा ॐ जातवेदसे सुनवामसोमपराजे यतो निदहातिवेदः अनःपरशतति दुर्गाणि विश्वानावे वसिन्धन्वरिताग्निः तावग्निवर्णां तमसाज्ज्वलन्तीं वैरोचनीं कर्मफलेषु दुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसि तरसे नमः अग्ने त्वं वारयानभ्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा ओश्च पृथ्वी बहुला न उर्वे भवातोकायतनयाय संयोः विश्वानिनो दुर्गः जातवेदस्यन्धं ददातुरितातिपर्षि अग्रे अत्रिवन्मनसा गृणानोऽस्माकं बोध्यविता तनोनाम् ऋतराजितकं सहमानमुग्रमग्निकं हुवेम परमात् सदस्तात् सनत्परशदति दुर्गाणि विश्वाक्षामद्देवो अभिदुरिताद्यग्निः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः ॐ प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती येनामभिद्र्यवतु स्वाहा ॐ शञ्च मे मयश्च मे प्रियञ्च मे नु कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे ख्यात्रञ्च मे सोश्च मे क्रतोश्च मे वीरञ्च मे हयश्च मरुतञ्च मे मृतञ्च मे लक्ष्मञ्च मे रामयश्च मे जीवादुश्च मे दीर्घायुत्वञ्च मे नमित्रञ्च मे भयञ्च मे सुयञ्च मे शयनञ्च मे सोषा च मे सुदिनञ्च मे स्वाहा ॐ भातारातिस्तवितेरञ्जुषन्दां प्रजापतिन्निधिपतिन्नो अग्निः त्वष्टा विष्णुः प्रजया सकं रथाणो यजमानाय द्रविणं दधातु स्वाहा ॐ यानावः उषतो देवदेवान्तान् प्रेरयस्वे अग्ने दधस्ते पावमाना बलवाना हवेगं शिवसुङ्घं वन्दिगमातिष्ठतानो यज्ञ यज्ञं गच्छ यज्ञपतिं गच्छ स्वाङ्गालिं गच्छ स्वाहा ॐ एषते यज्ञो यज्ञपते सासोक्तवागः सुवीरः स्वाहा ॐ देवागातविदो गातं मित्रागातविदमनसस्पत इमन्नो देवदेवेषु यज्ञः स्वाहा
पूर्णाहुति मुहूर्तः सुमुहूर्तोऽस्ति भवन्तो ब्रुवन्तो हर नमः पार्वती पतये हर हर महादेव अम्बा माता की गोविंदा पृथिवी जनयन् देव एकः यो वेदादौ स्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिरेनस्य यः परः स महेश्वरः ॐ अग्नेय सुपथाराजेस्मान् विश्वानि देवभुजनानि विद्वान् योद्धस्मञ्च पुराणवेनः भूयिष्ठान् तेन पदस्मिन् विदेव तव शुक्रादभानवे भरत्वम् अभ्यं मटिञ्जाग्नयेतपूर्वम् हरि ओम ಹಿಂಗೆ ಚಂಡಿಕಾ ಹೋಮ ಪೂರ್ಣಾಹುತಿ ದೀಪಾರಾಧನೆ